अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। कटरा वैष्णोदेवी मार्गे भूस्खलनस्य अनन्तरम् अस्थायिरूपेण यात्रा अवरुद्धा कृता। गृहमन्त्री अमितशाहः मुख्यमन्त्रिणा उपराज्यपालेन च सह स्थितेः विवरणं पृष्टवान्। अद्य तावत् जम्मू इत्यत्र जलप्लवस्थितेः समीक्षां कुर्यात् उमर अब्दुल्ला इत्यसौ। जम्मू काश्मीर पंजाब हरियाणा राजस्थान इत्येतेषु राज्येषु अतिवृष्टिपरा सञ्चेतना। हिमाचलप्रदेशे अद्य वृष्टेः तीव्रता अपेक्षया न्यूना भवेत्, परं चम्बा कुल्लू मनाली मंडी इत्येतेषु अथ समीपवर्तिषु क्षेत्रेषु जनजीवनमस्ति अस्तव्यस्तम्। व्हाइट हाउस इत्यत्र अद्य भवेत् इस्राएल गाजा संघर्ष विषये महत्वपूर्णमुपवेशनम्। संयुक्त राज्य अमेरिका देशः एतस्य वर्षस्य अन्तं यावत् संघर्षस्य निर्णायकत्वम् अनुमिनोति। देशे अद्य गणेश चतुर्थी पर्व सोत्साहम् आचर्यमाणं। प्रायः प्रतिगृहं गणपतिप्रतिमायाः पूजनं जायमानम्। मन्दिरेषु मण्डपेषु चापि गुञ्जायमानः गणपति बप्पा मोर्या इत्युद्घोषः। एशियन शूटिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां सिफ्थ कौर साम्रा इत्येषा भारताय स्वर्णपदकद्वयं प्रापितवती। 50 मीटर राइफल 3 पोजिशन इत्येतस्मिन् वर्गे ऐतिहासिकं जयम् अर्जितवती असौ। अथ वार्ताः विस्तृतीकृताः। कटरा वैष्णोदेवी तीर्थमार्गे भूस्खलनस्य समनन्तरम् अस्थायिरूपेण तत्र यात्रा प्रशासनेन अवरुद्धा कृता अस्ति। गृहमन्त्री अमितशाहः मुख्यमन्त्रिणा अथ उपराज्यपालवर्येण सह स्थितिविषये तत्र चर्चां कृतवान्। अद्य तावत् जम्मू इत्यत्र जलप्लवस्थितेः समीक्षाम् उमर अब्दुल्ला इत्यसौ कुर्यात्। जम्मू कश्मीर पंजाब हरियाणा राजस्थान इत्येतेषु राज्येषु अतिवृष्टिः जायमाना अस्ति। एतदर्थं विभागेन सञ्चेतना अपि प्रकाशिता अस्ति। हिमाचलप्रदेशे तावत् अद्य वृष्टेः तीव्रता अपेक्षया न्यूना भवेत् इत्यपि विभागेन संसूचितम्। चम्बा कुल्लू मनाली मंडी इत्येतेषु अथ तत्समीपवर्तिषु क्षेत्रेषु जनजीवनम् अस्तव्यस्तमस्ति। दिल्ल्यां चिकित्सालयपरियोजनायां प्रवञ्चनाप्रकरणे आम आदमी पार्टी इति दलस्य नेतुः सौरभ भारद्वाजस्य गृहे रात्रिं यावत् प्रवर्तननिदेशालयेन निरीक्षणं कृतम्। 6,00,00,000,000 संकल्पितायां चिकित्सालयीयपरियोजनायां नियमविरुद्धाचरणप्रसङ्गे एतत् निरीक्षणं कृतं गतम्। अवधानयोग्यं यत् एतस्मिन् प्रकरणे भ्रष्टाचाररोधिविभागः अपि निरीक्षणं करोति इति। भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य अध्यक्षः वी नारायणन् इत्यसौ उक्तवान् यत् भारतेन एतावता यावन्तः अपि उपग्रहाः अन्तरिक्षं प्रेषिताः तेषु प्रतिशतं 93 प्रक्षेपणं विगतेषु 10 वर्षेषु एव अभवत्। असौ उक्तवान् यत् एतत् अङ्कनं देशस्य अन्तरिक्षक्षेत्रीयां प्रगतिम् अथ प्राविधिकक्षेत्रीयाम् आत्मनिर्भरतां प्रमाणयति इति। After Honorable Prime Minister Modi ji took over as the Prime Minister of this country, we have conceived, built and launched a satellite, 1000 kg communication satellite, and donated to South Asian country under his leadership. Till today, 433 satellites of 34 foreign countries and 132 satellites of India is launched. Out of that, 93% satellites were launched during last 10 years. And that is the significant growth of India. नवदिल्ल्यां प्रगति मैदान स्थिते भारतमण्डपम् इत्यत्र नोएडास्थ गायत्री चेतना केन्द्रस्य स्थापनादिवसस्य भव्यः उत्सवः आयोजितं गतः। उत्सवः एषः नूनं राष्ट्रजागरणदिशि महत्त्वपूर्णः पदक्रमः इति वक्तुं शक्यम्। एतस्मिन् वर्षे आयोजितस्य उत्सवस्य एतस्य मुख्यः विषयः आसीत् राष्ट्रजागरणस्य समयः आगतः इति। कार्यक्रमे एतस्मिन् मादकद्रव्यरहितस्य आदर्शग्रामसंयुतस्य शक्तिसम्पन्नस्य भारतस्य सङ्कल्पख्यापनं जातम्। एतस्मिन् अवसरे केन्द्रीयमन्त्रिणः शिवराज सिंह चौहान, गजेन्द्र सिंह शेखावत, दुर्गादास उइके इत्येतान् समेत्य अन्ये
अनेक गणमान्यजनाः उपस्थिताः आसन्। अत्र केन्द्रीयमन्त्री शिवराज सिंह चौहानः राष्ट्रनिर्माणे संस्कृतेः शिक्षायाः आध्यात्मिकमूल्यानां च सविशेषं महत्त्वं प्रतिपादितवान्। तो 100 साल होने वाले हैं। इस समय जब हम साक्षी हैं, अखंड दीप प्रज्वलित होने के 100 वर्ष, और उसी दीप की लौ में हम देखते हैं कि परम पूज्य गुरुदेव हमारा मार्गदर्शन लगातार कर रहे हैं। वंदनीय माता जी का आशीर्वाद मिल रहा है। कार्यक्रमस्य अन्ते तावत् सक्रिय कार्यकर्तृवर्गस्य अपि सम्माननं जातम्। इह केन्द्रीयमन्त्री गजेन्द्र सिंह शेखावतः तावत् राष्ट्रगतदृढतार्थं समाजस्य किं वा सामूहिकस्य जागरणस्य आवश्यकता विषये निरूपितवान्। लोक निर्माण के विचार और लोक निर्माण को सबको समृद्ध करने के विचार के पर काम करने वाले संगठन के जीवन में ये 100 साल का कालखंड बहुत छोटा समय होता है, लेकिन इस 100 साल के छोटे से कालखंड में इस विचार ने जो कभी परम पूजनीय गुरुदेव के मस्तिष्क में सजित हुआ होगा, उत्पन्न हुआ होगा, आज उस विचार ने इतने विशाल वटवृक्ष का रूप लिया है। मैं इस विशाल वटवृक्ष की विशालता को, उनके विचार के इस विराट रूप को नमन करते हुए एक बार फिर पूजनीय गुरुजी के को स्मरण करते हुए उनको प्रणाम करना चाहता हूं। दिल्ली स्थिते भारतमण्डपम् इत्यत्र लोकसभाध्यक्षेण ओम बिरला वर्येण राजीव मल्होत्रा विरचितस्य द बैटल फॉर संस्कृत इत्याख्यस्य पुस्तकस्य संस्कृतसंस्करणं लोकार्पितम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य अथ इन्फिनिटी फाउण्डेशन इत्यस्य संयुक्ततत्त्वावधाने कार्यक्रमः एषः आयोजितं गतः। कार्यक्रमे राष्ट्रीय स्वयंसेवक संघस्य सहसरकार्यवाहः कृष्णगोपालवर्यः, भारतीय भाषा समितेः अध्यक्षः चमू कृष्णशास्त्रीवर्यः, केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेड़ीवर्यः, अन्ये च गणमान्याः संस्कृतानुरागिणः च उपस्थिताः आसन्। कार्यक्रमे लोकसभाध्यक्षः संस्कृतस्य पुनरुज्जीवनपरं संकल्पं स्मृतवान्। संस्कृतस्य महत्तां प्रतिपादयन् असौ संस्कृतसंरक्षणार्थं जनान् अध्यर्थितवान्। संस्कृत भाषा के अंदर चाहे वेद हो, चाहे पुराण हो, चाहे हमारे जितने भी महापुरुष रहे हो, भगवान रहे हो, हमारे संस्कृति को, हमारे विचार को दुनिया में फैलाने वाले महानायक हो, उन सब ने संस्कृत भाषा को मूल भाषा मानकर अपने विचार उस समय भी दिए, आज भी दुनिया को दे रहे हैं। और आज इसलिए देखेंगे कि भारत की संसद के अंदर भी, आप भारत की संसद के गेट पे जाएंगे तो ध्येय वाक्य संस्कृत में है। भारत के संविधान निर्माताओं ने भी उस समय संविधान जब निर्माण हुआ था, उस समय भी ध्येय वाक्यों को संस्कृत में उद्धृत किया है। और इसीलिए संस्कृत भाषा एक समृद्ध भाषा है, एक गौरवशाली भाषा है, जो केवल भारतीय सभ्यता, संस्कृति, विचार को नहीं, पूरी दुनिया को वसुधैव कुटुंबकम की अवधारणा के अंदर सबको साथ लेकर चलने वाली, सबके विचारों को, सबकी सभ्यता को लेने वाली कोई भाषा है तो वो संस्कृत भाषा है। सुधर्मा इत्याख्यं संस्कृतभाषिकं दैनिकसमाचारपत्रं 55 वर्षाणां यात्रां पूर्णमकरोत्। न केवलं भारते अपितु विश्वस्मिन् विश्वे संस्कृतभाषायां प्रकाश्यमानं दैनिकपत्रमस्ति एतत्। मैसूरुतः प्रकाश्यमानस्य एतस्य समाचारपत्रस्य प्रथमं प्रकाशनं 87-1900 वर्षे जातमासीत्। ततः प्रभृति अद्यावधि एतत् समाचारपत्रं संस्कृतपाठकेभ्यः उपलब्धं भवति। अस्य समारम्भं वरदराज अय्यङ्गारवर्यः कृतवान् आसीत्।
सम्प्रति च जयलक्ष्मी सम्पत्कुमारवर्या एतस्य समाचारपत्रस्य सम्पादनाधिकार्यं निर्वहति। संस्कृतभाषायाः प्राचीनं प्रामाणिकं च दैनिकवार्तापत्रमस्ति सुधर्मा इत्याख्यम्। क्रीडा विज्ञान प्रविध्यादीनाम् आधुनिकविषयाणां समावेशः एतस्य वार्तापत्रस्य महत्ताम् अभिवर्धयति। तावत् 55 वर्षाणि एतेन वार्तापत्रेण प्रपूर्णानि एतद्धि समेषां संस्कृतसेविनां कृते गौरवविषयः। डॉक्टर गोस्वामी गिरधारीलाल शास्त्री प्राच्य विद्या प्रतिष्ठानेन 10 दिवसीयस्य संस्कृतव्यवहारशिबिरस्य समारम्भः कृतः। एतद्धि संस्कृतव्यवहारशिबिरं दिल्ल्याम् इब्राहिमपुरस्थिते श्रीनिवास संस्कृतविद्यापीठे प्रवर्तमानमस्ति। संस्कृतभाषायाः व्यावहारिकं ज्ञानम् अथ सम्भाषणाभ्यासः गुरुकुलछात्राणां कृते भवेत्, तदर्थम् एतस्य शिबिरस्य आयोजनं क्रियमाणमस्ति। तावत् शिबिरस्य उद्घाटनसत्रे डॉक्टर गोस्वामी गिरधारीलाल शास्त्री प्राच्य विद्या प्रतिष्ठान पक्षतः प्रसिद्धः संस्कृतविद्वान् डॉक्टर जीतराम भट्टः अथ विद्यापीठपक्षतः च स्वामी जनार्दनाचार्यः समुपस्थितौ आस्ताम्। अद्य गणेशचतुर्थी पर्व अस्ति। गणेशचतुर्थी प्रायः समग्रे भारतदेशे आचर्यमाणं पर्व अस्ति। कुत्रचित् गौरीपर्वणः आचरणं न भवति चेदपि गणेशचतुर्थी तु सर्वे आचरन्ति एव। अयं गणेशः गौरीपुत्रः इत्येव प्रसिद्धः। देशस्य सर्वमन्दिरेषु भक्ताः गणपतिदर्शनं सश्रद्धं कुर्वन्तः सन्ति। अथ यथायथं मण्डपेषु अपि गणपतिपूजनं भव्यतया जायमानमस्ति। एशियन शूटिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां सिफ्थ कौर सामरा इत्येषा भारतार्थं स्वर्णपदकद्वयं प्रापितवती। 50 मीटर राइफल 3 पोजिशनिंग इत्येतस्मिन् वर्गे ऐतिहासिकं जयम् असौ अर्जितवती इति अवधातव्यम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।